धात्वर्थविचारे नवीनपक्षः इति उक्तम्। तर्हि प्रथमं धातुः नाम कः इति वक्तव्यं। तर्हि तत्र सूत्रं किं? भूवादयो धातवः इति तत्र उक्तं। तेन एव च वादिः इति कश्चन गणः विद्यते। तस्मिन् गणे विद्यमानाः सर्वेपि धातवः इति उच्यन्ते। एकः विषयः। एवञ्च धातुः नाम कः इत्यत्र किं प्रमाणं विद्यते? सूत्रमेव प्रमाणं विद्यते। एकः विषयः। इदानीं धातोः अर्थः व्यापारः इति वक्तव्यं। धातोः एकः अर्थः फलम्, एकः अर्थः व्यापारः इति वक्तव्यं। तत्र किं प्रमाणम् इति विचारः भवति। भुवादयो धातवः इति सूत्रस्य द्विविधव्याख्या विद्यते। प्राचीनैः काचन व्याख्या कृता, नवीनैः काचन व्याख्या कृता। एवं कश्चन विषयः अस्माकं शीर्षकस्य दार्ढ्यसम्पादनाय उच्यते। यदि तत्र समयः स्यात् तर्हि वद, स्वतन्त्रतया भाषणं कुरु। ईषत् तत्र कण्ठस्थीकरणं तावत् न प्रशंस्यते। अतः द्विवारं त्रिवारं चतुर्वारं वा आरम्भप्रभृति अवसानपर्यन्तम् एकवारं पठ। तदनन्तरं तत्र गत्वा भाषणं कुरु। तत्र सम्यक् भवति। प्रथमं मया यद् उच्यते तत्सर्वं शृणु। तत्र भूवादयः इति उच्यते किल। वस्तुतः भू आदयः वादयः इति वक्तव्यं। सूत्रकारः तावत् भूवादयः इति उक्तवान्। किमर्थं तथा उक्तवान् इति संशयः। तत्र काशिकाकाराः ते तावत् प्राचीनाः। भट्टोजीदीक्षितात् प्रभृति सर्वेपि नवीनाः इति उच्यन्ते। ततः पूर्वविद्यमानाः सर्वेपि प्राचीनाः। काशिकाकारः प्राचीनः। सः वदति भूवादयः इत्यत्र भू आदयः भूवादयः। भ इति किमर्थम् इति प्रश्नः। तदानीं भ इत्येव सः वदति ग्रन्थस्य आदौ मङ्गलं स्यात्, अन्तेपि मङ्गलं स्यात्, मध्येपि मङ्गलं स्यात्। महाभाष्यकारः वदति मङ्गल आदीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति। तर्हि ग्रन्थमध्ये मङ्गलं स्यात् इति विचिन्त्य आचार्यः पाणिनिः किं कृतवान्? भू आदयः भूवादयः इति उक्तवान्। एवञ्च मङ्गलमेव तस्य मङ्गलार्थमेव पकारः प्रयुक्तः इति भाष्यकारः। परन्तु भट्टोजीदीक्षः किं कृतवान्? दीक्षितः भूप्रभृतयः वा सदृशाः इति उक्तम्। वा नाम कः इत्युक्ते वा इति कश्चन धातुः। कः? वा गतिगन्धनयुक्तो वायुः। वायुः किं करोति इत्युक्ते सदा चलति। सदा चलति इत्युक्ते सदा व्यापारः विद्यते एव। तर्हि भट्टोजी किं कृतवान्? भूप्रभृतयः क्रियावाचिनः वादयः इति अर्थं कल्पितवान्। क्रियावाचिनः तर्हि तत्र ये क्रियावाचिनः सन्ति वादयः सन्ति तेषामेव धातुः इति संज्ञा इति वदति भट्टोजी। तर्हि किं सिद्धं? धातोः व्यापारः अर्थः क्रिया नाम व्यापारः नाम समानः एव। अन्यदपि अत्र न लिखितं। व्यापारो भावना सैव उत्पादना सैव च क्रिया कृणो कर्मकतापत्तेः न हि यत्नोऽर्थयुष्यते इति काचन कारिका तावत् तत्र न उक्तं। तदपि वक्तव्यं वस्तुतः। भवतु व्यापारः भावना उत्पादना इति एतत् सर्वं समानमेव। एतत् सर्वं समानमेव। एवञ्च यत्नः इत्युक्ते यत्नः अपि धातोः व्यापारे अन्तर्भूतः। किं वक्तव्यं? धात्वर्थव्यापारे धातुः नाम शब्दः। अर्थः इत्युक्ते वाच्यः। सः व्यापारः भेदः उच्यते। व्यापारो भावना सैव उत्पादना सैव च क्रिया क्रियः अकर्मकतापत्तेः न हि यत्नः अर्थयुष्यते इति विद्यते। यत्नः इत्युक्ते एव तस्यापि अत्रैव अन्तर्भावः इति वक्तव्यम्। अतएव भट्टोजी किं कृतवान्? भूवादयः धातवः इति सूत्रस्य एव अर्थविवरणवेलायां क्रियावाचिनः वादयः इति उक्तवान्। तर्हि किम् आयातं? धातोः क्रिया एव अर्थः इति तत्रापि सिद्धम्। अयं कश्चन विषयः। तदनन्तरं कौण्डभट्टः किं कृतवान्? भूषणसारं प्रणीतवान्। एवञ्च सोऽपि नवीनः। सः किमुक्तवान्? फलव्यापारयोः धातुः आश्रयेतु तिङ्स्मृताः इति उक्तवान्। सोऽपि स्वतन्त्रतया न उक्तवान्, अपि तु प्राचीनेन भाष्यकारेण यदुक्तं तद्वत् वाक्यपदीयकारेण भर्तृहरिणा यदुक्तं तत्सर्वं क्रोडीकृत्य एव सः उक्तवान्। एवञ्च यद्यपि नवीनः तथापि
प्राचीनग्रन्थानापेक्षया अतीव भेदः विद्यते इति नास्ति। एतेव कौण्डभट्टः फलव्यापारयोः धातुः भवतु धातोः व्यापारः अर्थः इत्यत्र किम् अतीव मुख्यं प्रमाणं किमपि विद्यते वा इति चेत् विद्यते। किं विद्यते? यास्कस्य वचनं विद्यते। यास्कः किम् उक्तवान्? भावप्रधानम् आख्यातम् इति उक्तवान्। किम् उक्तवान्? भावप्रधानम् आख्यातम्। आख्यातं नाम किम् इत्युक्ते तिङ् प्रत्ययः आख्यातम् इति उच्यते। तिङ् प्रत्ययः इति उच्यते। प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति विद्यते। तिङ् इत्युक्ते कदाचित् अस्माभिः तिङन्तं दृश्यते किल, तद्वत् आख्यातम् इत्युक्ते आख्यातान्तं दृश्यते। पचति इत्यत्र आख्यातं किं? ति इति। आख्यातान्तं किं? पचति इति। तद्वत् तस्मिन् सूत्रे भावप्रधानम् आख्यातं सत्त्वप्रधानानि नामानि इति आख्यस्य वचनं। कः अर्थः इत्युक्ते तिङन्तस्थले भावः एव प्रधानः। तिङन्तस्थले भावप्रधानम् आख्यातं। भावः नाम कः? व्यापारः एव। एवञ्च यास्कस्य वचनं मनसि निधाय एवं कल्पितवान् कः? कौण्डभट्टः। भवतु इदानीं कौण्डभट्टरीत्या पश्यामः। एवमपि वक्तुं शक्यते तत्र स्वतन्त्रतया वद, केवलम् आधारार्थम् इदम् अस्ति। कः अर्थः? फलव्यापारयोः धातुः। धातोः फलं व्यापारः इति द्वौ अर्थौ। आश्रये तु तिङसंयुताः। तिङ् प्रत्ययस्य आश्रयः अर्थः। आश्रयः इत्युक्ते आधारः इत्यर्थः। तर्हि का आकाङ्क्षा जायते? कस्य आश्रयः इति जायते। तर्हि समीपे किं विद्यते? फलं व्यापारः इति। एवञ्च फलस्य आश्रयः व्यापारस्य आश्रयः। एवञ्च तिङ् प्रत्ययस्य फलाश्रयः व्यापाराश्रयः इति द्वौ अर्थौ। धातोः फलं व्यापारः इति द्वौ अर्थौ। सम्पन्नं वा? फलाश्रयः नाम कः इत्युक्ते कर्मकारकमेव फलाश्रयः। किं? कर्मकारकः। व्यापाराश्रयः कः? कर्तृकारकः। एवञ्च तिङ् प्रत्ययस्य कर्ता कर्म इति द्वौ अर्थौ इति प्रथमपक्षे प्रथमस्तरे एवम् उच्यते। तदनन्तरं कश्चन विषयः सम्पन्नः। फलव्यापारयोः उभयोः मध्ये कस्य अर्थस्य प्राधान्यम् इत्युक्ते व्यापारस्य एव प्राधान्यम्। यद्यपि फलमपि धात्वर्थः, व्यापारः अपि धात्वर्थः, तथापि उभयोः मध्ये कः प्रधानः इत्युक्ते व्यापारः। किं कारणम् इत्युक्ते तत्र द्वे कारणे स्तः। एकं कारणं तावत् फलं कस्मात् उत्पद्यते? व्यापारादेव उत्पद्यते। अतः फलजनकत्वात् व्यापारः प्रधानः। अन्यः विषयः कः? यास्केन किम् उक्तं? भावप्रधानम् आख्यातम्। तत्र भावः नाम कः? व्यापारः। एवञ्च तदुभयमाश्रित्य यद्यपि धातोः द्वौ अर्थौ तथापि फलः एव प्रधानः इति कश्चन विषयः सम्पन्नः। तदनन्तरं व्यापारः विद्यते किल, धातोः अर्थः व्यापारः। सः व्यापारः द्विविधः दृश्यते अस्माकम् अनुभवे। सिद्धरूपः व्यापारः, साध्यरूपः व्यापारः इति द्विविधः। किं नाम सिद्धत्वम् इत्युक्ते यः व्यापारः द्रव्यवत् विद्यते, द्रव्यसदृशः प्रकाशते, सः व्यापारः किमिति उच्यते? सिद्धव्यापारः। द्रव्यवती इत्युक्ते कः अर्थः? द्रव्यम् अस्माकम् अनुभवे द्रव्यम् इत्युक्ते सर्वमपि द्रव्यम् एकेन लिङ्गेन विशिष्टं स्यात्, एकेन वचनेन एकया संख्यया विशिष्टं स्यात्, एकेन कारकत्वेन विशिष्टं स्यात्। सर्वमपि द्रव्यं लिङ्गविशिष्टं, संख्याविशिष्टं, कारकविशिष्टं च स्यादेव। घटः इत्युक्ते एकत्वं विद्यते, घटः अस्ति इति वदामः, तत्र पुंस्त्वं विद्यते, कर्तृत्वं विद्यते वा? एवमेव पाकः अस्ति इत्युक्ते अपि विक्लित्यनुकूलः व्यापारः। तत्रापि सः व्यापारः कथमिव अस्माकं मनसि प्रतीयते इत्युक्ते पाकव्यापारः, तत्र पुंस्त्वं विद्यते, पाकव्यापारे पुंस्त्वं विद्यते, एकत्वं विद्यते, कर्तृत्वं विद्यते इत्येव अस्माकं मनसि। अत एव पाकः इति प्रयुज्यते। एवं च कृदन्तस्थले, कस्मिन् स्थले? पाकः, पाचकः इत्यादि कृदन्तस्थले कथं विद्यते व्यापारः?
सिद्धरूपः विद्यते द्रव्यवत् प्रकाशते तत्र किं प्रमाणं कृदभिहितः भावः द्रव्यवत् प्रकाशते कृत् इत्युक्ते कृत्प्रत्ययः अभिहितः नाम उक्तः कृत्प्रत्ययेन उक्तः भावः द्रव्यवत् प्रकाशते इति तत्र प्रमाणं परन्तु तिङन्तस्थले यदि पश्यामः तर्हि पचति इत्युक्ते तत्रापि पाक अनुभवः भवति तत्र पाकव्यापारः तत्र पुंस्त्वं नास्ति एकत्वं नास्ति कर्तृत्वम् इत्यादिकं नास्ति अतः तिङन्तस्थले विद्यमानव्यापारः साध्यव्यापारः कृदन्तस्थले विद्यमानः व्यापारः सिद्धव्यापारः इति भेदः विद्यते तत्र प्रमाणमपि वाक्यविद्यमानं दत्तं विद्यते अनन्तरं किं विद्यते सः कश्चन पृच्छति न सः अपचत् देवदत्तः अपचत् अपाक्षीत् इति वदामः तत्र पाकक्रियः तावत् सिद्धः नाम रेडि कम्प्लीटेड् सिद्धरूपः विद्यते किल इति पृच्छति अत्र वदति न तत्र सिद्धः नाम तत्रापि व्यापारः सिद्धः एव परन्तु इतः पूर्वं मया उक्तं किल लिङ्गसङ्ख्यादि अन्वययोग्यत्वम् इति तद्रूपः नास्ति सः कालकृतः सः अर्थात् அந்த வியாபாரமானது முடிஞ்சுடுத்துன்றது எதை வச்சுன்னு வந்து காலத்தை வச்சுன்னு வருது एवञ्च अपचत् अपाक्षीत् इत्यादि स्थलेषु यद्यपि व्यापारः सिद्धरूपः सः तावत् निर्वर्तितरूपः किं रूपः सिद्धं प्रददन्त न तु द्रव्यसङ्ख्यादि अन्वययोग्यरूपः सः कालकृतः अतः सः इति सः विषयः उक्तः तदनन्तरम् अन्यः विषयः तत्र पचति इति वदामः पच् धातोः व्यापारः अर्थः विकृत्यनुकूलः व्यापारः तस्य कदाचित् पाचकः पचति इति वदामः सः तावत् स्थालीम् उपरि निक्षिपति तदनन्तरं पाचकः पचति इति वदामः तदा तावत् सः स्थालीम् अधः निक्षिपति तदानीं पाचकः पचति इति वदामः तदानीं सः अधः वेधांसि निक्षिपति वेधांसि उपस्कुरुते वेधांसि निक्षिपति तर्हि एकः एव पच् धातुः तत्र अनेके अर्थाः सम्भवन्ति वा इति संशयः अधिश्रयणम् अधश्रयणं चिल्लुपरिधारणम् इत्येवं रीत्या बहवः अर्थाः सम्भवन्ति वा तर्हि नानार्थकः वा सः धातुः यतः व्यापारः एकरूपः नास्ति कुत्रचित् व्यापारः अन्यरूपः विद्यते कुत्रचित् व्यापारः अन्यरूपः विद्यते तर्हि नानार्थकः वा इति तदानीं वदति न धातोः यः व्यापारः तत्र अवच्छेदकत्वेन शक्यतावच्छेदकत्वेन बहवः सन्ति तथापि वयं किं कुर्मः अस्माकं बुद्धिः तावत् एका एव अनुगमकत्वेन अनुगता बुद्धिः एका एव अर्थात् कुत्रचित् पाकः इत्युक्ते अधिश्रयणम् अधश्रयणं चुल्लुप्रधारणम् एवं भिन्नभिन्नव्यापाराः यद्यपि सन्ति तथापि अस्मादारभ्य एतत्पर्यन्तम् एका एव क्रिया इत्येवं रूपेण वयं यदि चिन्तयामः तदानीं सर्वस्यापि शक्यतावच्छेदकस्य भिन्नभिन्नस्य शक्यतावच्छेदकस्य बहुत्वेपि तदवच्छिन्नः व्यापारः एकः एव स्यात् एवञ्च बुद्धिविशेषः एकरूपः अतः नानार्थकः न तदनन्तरम् अन्यः विषयः ननु धातोः द्वौ अर्थौ उक्तं किल द्वौ अर्थौ इति उक्तं फलं व्यापारः इति तर्हि पर्यायस्थलेषु वदामः सैन्धवः इति वदामः इत्युक्ते कस्मिंश्चित् प्रकरणे अश्वः स्वीक्रियते अन्यस्मिन् प्रकरणे लवणं स्वीक्रियते ज्ञायते वा हरिः इति वानरस्य नाम सिंहस्यापि नाम विष्णोः अपि नाम हरिः इति एकदा यदि वदामः तदानीम् एकस्य एव अर्थस्य यदि विष्णोः बोधः तदानीं वानरस्य न बोधः यदि वानरस्य बोधः तदानीं हरिणस्य न बोधः तर्हि एकस्मिन् स्थले एकः एव अर्थः बुध्यते तद्वत् पच् इत्युक्ते विकृतेः प्रतीतिः भवति अथवा व्यापारस्य उभयोः मध्ये एकः एव अर्थः प्रतीयेत इति किम् इति पृच्छति तथा नास्ति एकवृन्तगतफलद्वयम् आम्रफले स्तः वृक्षे आम्रफलद्वयं विद्यते यद्यपि फलं भिन्नभिन्नं तथापि तयोः वृन्तः तावत् एकः एव
இது அதை சேர்க்கக்கூடிய அந்த இது இருப்பார் காம்பு, அந்த காம்பு ஒன்று தான். அந்த காம்பை அடிச்சோம்னா எத்தனை பழம் வரும்? ரெண்டும் வரும்டா. மாம்பழத்து அந்த பழத்தை ஒன்றி அடிச்சோன்னா ஒன்று வரும், அது கரெக்டாக அந்த காம்பில் அடிச்சோன்னா ரெண்டும் செஞ்சு வரும். தத்வது ஏகசி ஏகவிருந்தகத்தை फलद्वयं न्यायः इति उच्यते तद्वत् युगपत् पच् इत्युक्ते फलस्य व्यापारस्य इति उभयोः अपि प्रतीतिः भवत्येव अपि அந்த விஷயம் சொல்லியாச்சு. तदनन्तरं पचति इत्यत्र कथं शाब्दबोधः அது சொன்னதான். இப்போ फलं विकृत्यनुकूलः व्यापारः मुनिपक्षे ரெண்டாயிரத்து. இந்த விக்லித்தி எங்கே இருக்குது? ஏதோ ஒரு ஆசிரியத்தில் இருக்குது. அப்போ அந்த ஆசிரியம் என்னன்னு சொல்ல எத்கிஞ்சித் ஆசிரிய நிஷ்டான்னு ஏதோ சொல்லிட்டேன். ஏன்னா தண்டுலம் பச்சத்தின்னா தண்டுலம்னு சொல்லலாம், தண்டுலம் இல்லாததுனால எத்கிஞ்சித் ஆசிரிய நிஷ்ட விக்லித்திய அனுகூலா அது ஒரு விஷயம். அப்புறமா இந்த வியாபாரம் இருக்கக்கூடிய ஆசிரியம் ஏதோ ஒரு ஆசிரியம் தான். ஆனால் ஏக அபின்ன ஆசிரிய நிஷ்டா, ஏகத்துவ விசிஷ்ட, ஏக அபின்னவா ஏகத்துவ விசிஷ்டம் போட்டுக்கலாம். ஏக ஆசிரிய நிஷ்டா, ஏகாசிரிய நிஷ்டான்னு சொல்லிக்க தப்பு இல்லை. ஒரு ஆசிரியத்தில் இருக்குது ஏக ஆசிரிய நிஷ்டா எத்கிஞ்சித் ஆசிரிய நிஷ்ட விக்லித்தி அனுகூலः वर्तमान काले व्यापारः.